चरितस्य विष्णुऋषिः उष्णच्छन्दः महालक्ष्मीर्देवतां शाकम्भरीशक्तिः दुर्गाबीजं वायुः तत्त्वं यजुर्वेदकस्वरूपं महालक्ष्मीप्रीत्यर्थे अर्थार्थे जपे विनियोगः। ओम अक्षस्पर्शुगदेषु कुलिशं पद्मं धनुः कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं खण्डां सुराभाजनं शूलं वाशसुदर्शने च तततिं हस्तैः प्रसन्नाननां सेवे सैर्भमर्दिनीमखमहालक्ष्मीं सरोजस्थिताम्। ओम ह्रीं ऋषिर्वाच स्वाहा देवासुरमुखयुक्तं पूर्णमक्तशतं पुरा महिषेसुराणामदिवे देवानां च पुरन्दरे स्वाहा। तत्रासुरर्महावीर्यैः देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रोऽभन्महिषासुरः स्वाहा। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गदा तत्र यत्रेशगिरिरध्वजो स्वाहा। यदा वृत्तं तयोस्तत्तन्महिषासुरचेष्टितं प्रदशाः कथयामासुः देवाभिभवस्थिरं स्वाहा। सूर्येन्द्राग्निनिलेन्दूनामिवस्य वरुणस्य च अन्येषां चाधिकारं स स्वयमेवातिष्ठति स्वाहा। स्वर्गानिराकृताः सर्वे तेन देवगणा भुवि विचरन्त्यतामर्थ्य मक्षेण दुरात्मना स्वाहा। एतत्त्वः कथितं सर्वम् अमरारिविचेष्टितं शरणं च प्रपन्नाः स्मो वतस्तस्य विचिन्त्यत स्वाहा। इत्थं नशम्यदेवानां वचांसि मतसूदनः चकारकोपं शम्भुच्च भृगुडे कुडिलाननो स्वाहा। ततोऽधिकोपपूर्णस्य चक्रणो वदनात् ततः निश्चक्राममहत्तेजो ब्रह्मणशङ्करस्य च स्वाहा। अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतं समगत्ते च तच्चैकं समगच्छत स्वाहा। अतीव तेजसः कूडं ज्वलन्तमिव पर्वतं ददर्शुस्ते सुरात् तत्र ज्वालाव्याप्तिदिगन्धरं स्वाहा। अधुरं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्ततत भून्नारि व्याप्तलोकत्रयेन्दुष स्वाहा। यतभूषां भुवं तेजः तेनाजायत तन्मुखं यामेन च भुवन् केश बाहवो विष्णुतेजस स्वाहा। सौम्येन स्तनयोरुक्मं मध्यं च इन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः स्वाहा। ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसः वसूनां च कराङ्गुल्यः कौबरेण च नासिकः स्वाहा। तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रदियं जज्ञे तदा पावकतेजसः स्वाहा। ध्रुवौ च सन्ध्योस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भोस्तेजसां शिवः स्वाहा। ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदां प्राहुः अमरामक्षार्थितः स्वाहा। शूलं शूलात् निष्कृष्य यद्रुवे चण्डिकां येयुः तस्य देवस्य यद्रु शूलं शूलादिनिष्कृत्य ततो तस्य पिनाकतः चक्रं च दत्तवान् कृष्णः समुत्पाड्य सुचक्रतः स्वाहा। शङ्खं च वर्णः शक्तिं दतौ तस्य हुदाशनः मारुतो दत्तवांश्चापं बाणपूर्णे तदेषुधि स्वाहा। वज्रमिन्द्रसमुत्पाड्य पुरुषादमरादिवः दतौ तस्य सहस्राक्षो खण्डाम् ऐरावतात् स्वाहा। कालदण्डातमोदण्डं पाशं चाम्बुकतिर्दतौ प्रजापतिक्षाक्षमालां दतो ब्रह्माकमण्डलः स्वाहा। समस्तरोमकूपेषु दशरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्य चर्मच्च निर्मलः स्वाहा। क्षीरोदच्छामलङ्कारम् अजरे च तदाम्बरे चूडामणिं तदा दिव्यं कुण्डले कडकानि च स्वाहा। अर्थचन्द्रं तदा शुभ्रं केयूरान् सर्वबाहुषु नूपुरो विमलत्तद्वत् ग्रवेगमनुत्तमं स्वाहा। अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददो तस्य परशुं चाति निर्मलं स्वाहा। अस्त्राण्यनेकरूपाणि तदा भेदं च दंशनम् अम्लानपङ्कजामालां शिरस्सुरस्य चावरां स्वाहा। अतताच्चरितिस्तस्य पङ्कजं चादिशोभनं किमवान् वाहनं सिंहं रत्नानि विविधानि च स्वाहा। तथा वशून्यं सूर्या पानपात्रं तनादिपः शेषश्च सर्वनागेशो महामणिविभूषितं स्वाहा। नागहारं ततो तस्य तत्रैव पृथिवीमिमाम् अन्यैर्विश्वजैर्देवी भूषणैरायुधस्तथा स्वाहा। सम्मानितान्दनादोच्चैः अट्टहासं कुर्मुः तस्यानाथेन होरेण कृष्णमापूजितं नभः स्वाहा। अमायतातिमहता प्रतिशब्दो महानभूत् चक्षुभौ सकलालोकाः समुद्राच्च चकम्बरे स्वाहा। चचालवसुधाचेनुः सकलाश्च मगीतराः तेति देवाच्च मुदा तामोचुः सिंहवाहिनीं स्वाहा।
तुष्टुर्मुनेश्चैनां सत्यनम्राल्ममूर्त्यः स्वाहा दृष्ट्वा समस्तं संक्षुप्तं त्रैलोक्यममरार्यः सन्नत्ताखिलसैन्यास्ते समुत्तस्तु उदाविदाः स्वाहा आह किमेतदिति क्रोधात् आभाष्यमखिशासुरः अभ्युतावत तं शब्दम् अशेषैरसुरैर्वृतः स्वाहा सततश्च ततो देवीं व्याप्तलोकत्रयन्तुषा पादाक्रान्त्या नदभुवं किरीटो लिखिताम्बरां स्वाहा क्षोभिदाशेषपादाळां धनुर्ज्यानि स्वनेनजां दिशोपुषसहस्रेण समन्ताभ्यागसंस्थितां स्वाहा ततः प्रवृते युद्धं तया देवी असुरद्विषां शस्त्रास्त्रबृहुता मुक्तैः आदिविदिगन्धरं स्वाहा नक्षासुरसेनानीः शिक्षराख्यमहासुरः यूथे चामरश्चान्यः शतरङ्गबलानिदः स्वाहा यदा नामैतैः षड्भिः उदग्राह्यमहासुरः ऐतदायुधानं च सहस्रेण महाहनुः स्वाहा पञ्चाशद्भिच्छनीतिः असुरो महासुरः ऐतानां शतैः षड्भिः बाष्कलो यूथेरणे स्वाहा यजवाचि सहस्रमुखैः अनेकैः परिवारितः प्रथोरथानां कोट्या च युद्धे तस्मिन् युध्यत स्वाहा मृडालाख्यो ऐतानां च पञ्चाशद्भिरथायुधैः युधे सम्यगे तत्र रथानां परिवारितः स्वाहा अन्ये च तत्रायुधशो गदनाकखैर्वृताः युतः सम्यगे देव्या सकतत्र महासुराः स्वाहा कोटिकोटिसहस्रैस्तु रथानां बन्दिनां तथा कयानां च वृतो युद्धे तत्रापुन्महिषासुरः स्वाहा तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तदा युतः सम्यगे देव्या खड्गैः परशुपट्टिशैः स्वाहा केचिच्च चिक्षुभो शक्तिः केचित् पाशां स्तदापरे देवीं खड्गप्रहारेस्तु तेतां हन्तुं प्रचक्रमुः स्वाहा सा विदेवी ततस्तानि शस्त्राणस्त्राणि चण्डिका लीलैव प्रचिच्छेद शस्त्रास्त्रवर्षिणि स्वाहा अनायस्ताननादेवी स्तूयमानासुरश्रुभिः ममोजासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरि स्वाहा स्वाभिक्रुद्धो तदसडो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्व हुदाशन स्वाहा निःश्वासनमुजेयां च विद्यमानारणे अम्बिका तयेव सत्यसम्बोधाः गणाः शतसहस्रशः स्वाहा छिन्नाः छिन्नग्रीवास्तथापरे शिरांसि पेतुरन्येषाम् अन्ये मध्ये विधारिताः स्वाहा विच्छिन्नजङ्घास्तु परे पेतुर्व्यामहासुराः एकबाहक्षचरणाः केचिद्देव्या वृथा कृताः स्वाहा छिन्ने विचान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधर्देव्या गृहीतः परमायुताः स्वाहा ननर्दच्छाबले तत्र युद्धे त्वरिदयाश्रिताः कबन्धा छिन्नशिरसः खड्गशक्तिष्टिपाणयः स्वाहा तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः स्वाहा पतिते रतनाकाश्वैः असुरैश्च वसुन्धरा अगम्या सा अभवत् तत्र यत्र भूत्संहारिणः स्वाहा शोणितौघावहानत्यः सत्यस्तत्र विशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां स्वाहा क्षणेन तन्महासैन्यम् असुराणां तदाम्बिका निन्ने क्षेमतावग्निः तृणदारुमहाचयं स्वाहा स च सिंहो महानादम् उत्सृजन्तु तकेसरः शरीरेभ्योऽमरारीणाम् असूनिव विचिन्नुति स्वाहा देव्या गणेशतैस्तत्र कथं युद्धं तथासुरैः यथैनां दुष्टवर्धवाः പുഷ്പവൃഷ്ടിമചോദിവി സ്വാഹ ആണ് ഇവിടെ ഹോമിച്ചത്. ഇനി ദ്വിതീയ അധ്യായത്തിൻ്റെ പൂർണ്ണാഹുതിയാണ്. ചാമുണ്ടായുച്ചേ സ്വാഹ. ഓം ഐം ക്ലീം ക്ലീം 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 ചാമുണ്ടായുച്ചേ സ്വാഹ. ഈ മധ്യമചരിതത്തിലെ തൃതീയ അധ്യായമാണ്. ദേവീമാഹാത്മ്യത്തിലെ ഏറ്റവും പ്രധാനപ്പെട്ട ചരിതമാണ് മധ്യമചരിതം. സാക്ഷാൽ ചണ്ഡികാ ദുർഗ ഭഗവതി എന്ന് പറയുന്നത് മഹാലക്ഷ്മിയാണെന്നാണ് പറയുന്നത്. അതുകൊണ്ട് ഈ ചരിതം വളരെ പ്രാധാന്യത്തോടു കൂടിയതാണ്. ദേവീമാഹാത്മ്യത്തിലെ ഏതെങ്കിലും ഒരു ചരിതം മാത്രമായിട്ട് ജപിക്കരുതെന്നാണ് വിധി. ഏകേനവാ മധ്യമേന നൈകേന ഇതരോരിഹ എന്നാണ് വിധി. അഥവാ ജപിച്ചാൽ മധ്യമചരിതം മാത്രമേ ജപിക്കാവൂ. അതുകൊണ്ടാണ് ഏകേനവാ മധ്യമേന നൈകേന ഇതരോരിഹ. ഏതെങ്കിലും ഒരു ചരിതം മാത്രമായിട്ട് ജപിക്കുകയാണെങ്കിൽ അത് മധ്യമചരിതമായിരിക്കണമെന്ന് വിധിയുണ്ട്. അതുകൊണ്ട് ഈ ചരിതം അത്യന്തം പ്രാധാന്യത്തോടു കൂടിയതാണ്. മഹിഷാസുരൻ്റെ സൈന്യത്തെ വധിക്കുന്നതായ ഭാഗമാണ് 2-ാം അധ്യായം.
മൂന്നാമത്തെ അധ്യായം കൊണ്ടുള്ള ഹോമമാണ് ഇനി നടത്തുന്നത്. ഈ അധ്യായത്തിൽ ദേവി മഹിഷാസുരനെ നിഗ്രഹിക്കുന്നതാണ്. ഈ ചരിത്രത്തിൻ്റെ 3 അധ്യായങ്ങളുടെ അവസാനം എല്ലാവർക്കും ഇവിടെ പൂർണ്ണാഹുതി ചെയ്യാവുന്നതാണ്. ഓം നിഹന്യമാനം ദസൈനം അവലോക്യ മഹാസുരഃ സേനാനീ ചുക്ഷുര കോപാത് ജയോ യോദ്ധമതാംബികാം സ്വാഹ സദേവീം ശരവർഷേണ വവർഷസമരേസുരഃ യഥാ മേരുഗിരേഹ ശൃംഖം ത്വയ വർഷേണ ത്വയദഗ സ്വാഹ തസ്യ ചിത്വാ തതോ ദേവി ലീലേവ ശരോത്കരാൻ ജഘാനതുരകാൻ ബാണൈഃ യന്താരം ചൈവ വാചിനം സ്വാഹ ചിച്ഛേദക്ഷതനുഃ സദ്യോ സ്വചം ചാതി സമുച്ഛൃതം ദിവ്യാഥ ചൈവ ഗാത്രേഷു ഛിന്നധന്വാനുമാശുഗൈഃ സ്വാഹ स चिन्नधन्वा विरधो हताशो हतसारथिः अभ्यतावततां देवीं खड्गचर्मधरो असुरः स्वाहा सिंहमागत्य खड्गेन तीक्ष्णदारेण मूर्धनि आचखानभुजे सव्ये देवीमप्यतिवेगवान् स्वाहा तस्याः खड्गो भुजं प्राप्य अभारनृपनन्दन ततो चक्राः शूलं सह कोपात् अरुणलोचनः स्वाहा चिक्षेप च ततस्तत्तु भद्रकाळ्य महासुरः ज्वाचिल्यमानं तेजोभिः रविबिम्बविवाम्बरा स्वाहा दृष्ट्वा तथापदशूलं देवीशूलममुञ्चत तेन तत्क्षतथा नीतं शूलं स च महासुरः स्वाहा खदे तस्मिन् महावीर्ये महिष्यस्य च मूपतौ आचगामगजारूढः चामरस्तदशार्दनः स्वाहा स्वभिशक्तिममोजात देव्यास्तामम्बिकाधृतं पुङ्गाराभिगतां भूमौ वादयामास निःस्पृहा स्वाहा पतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरकशूलं बाणैस्तदभिसाचिनत् स्वाहा ततः सिंहसमुत्पत्य गजकुम्भान्तरस्थितः बाहुयुद्धेन यूथे तेनोच्चैस्त्रदशारिणा स्वाहा युध्यमानो ततस्तौ तु तस्मान्नागान्महिङ्गतौ योधाद्यति सम्भ्रंथौ प्रहारेरिति दारुणैः स्वाहा ततो वेगात्खमुत्पत्य निपत्यच्च मृगारिणा करप्रहारेण शिरः चामरस्य पृथक्कृतं स्वाहा उदग्रच्छगणैर्देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलैश्चैव कराळच्छिनिवादितः स्वाहा देवी क्रूथागदापातैः चूर्णयामास चोत्तदं बाष्कलं भिन्धिपालेन बाणैस्ताम्रं तदान्तकं स्वाहा उग्रास्यमुग्रवीर्यं च तथैव च महाघनिं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी स्वाहा बिडालस्यासिनाकायात् पादयामास वैश्यरः दुर्धरं दुर्मुखं चोभौ शरर्निन्नेमक्षयं स्वाहा एवं संक्षीयमाणे तु स्वसैने महिषासुरः माहिषेण स्वरूपेण त्रासयामास तान् गणान् स्वाहा कांक्षित्तुण्डप्रहारेण खुरक्षेपैस्तदापरान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् स्वाहा वेगेन कांक्षितपरान् पादेन भ्रमणेन च मकीतलः शृङ्गाभ्यां पर्वतानुच्छान् चिक्षेपच्छन्दनाथ च स्वाहा वेगभ्रमणविक्षुण्ण मकीतस्य विशेरिता लाङ्गूलेन हतच्छाब्दिः प्लावयामास सर्वतः स्वाहा तुदशरङ्गविभिन्ना च खण्डं खण्डं यूर्खनाः श्वासानिलास्ताः शतशो निवेतृनवस्वचनाः स्वाहा इति क्रोधसमात्मातम् आवदन्तमहासुरं दृष्ट्वा सा चण्डिका कोपं तत्पथाय तदा अकरोत् स्वाहा सा क्षिप्त्वा तस्य वैपाशं तम् अबन्तमहासुरं तत्याचमाहिषं रूपं स्वपिबद्धो महामृते स्वाहा ततः सिंहो अभवत्सद्यो यावत्तास्यम्बिका शिरः शिनत्ति तावत् पुरुषः खड्गपाणिनिदश्यत स्वाहा तद एवाशु पुरुषं देवी चिच्छेदसायिकैः तं खड्गचर्मणा सार्तं ततः स्वभुन्महागजग स्वाहा करेण च महासिंहं तं चकर्षचकर्षज कर्षतस्तु करं देवीं खड्गेन निर्गन्तत स्वाहा ततो महासुरो भूयो माभिषम्बुभ्रास्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं स्वाहा ततः क्रोता जगन्माता चण्डिकापानमुत्तमं बभुः पुनः पुनश्चैव जघासारुणलोचन स्वाहा ननर्दच्छासुरस्वभि बलवीर्यमतोत्ततः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिबोधनान् स्वाहा सा च तान् प्रहितास्तेन चोर्णयन्ती शरोत्तरैः उवाच तं मदोतु तं हराकाकुलाक्षरं स्वाहा गर्जक्षणं मूढ मधु यावत् पिबाम्यहं मया त्वयि हतयत्रैव गर्जिष्यन्त्याश्च देवताः स्वाहा ऋषिर्वाच स्वाहा एवं मुक्त्वा समुत्पत्य सारूढात् महासुरं पादेन आक्रम्य खण्डे च शूलेन मथाडित स्वाहा ततः स्वपिपथाक्रान्तः तया निच मुखात् ततः अर्थनिष्क्रान्त एवासीत्
देव्या वीर्येण संवृतः स्वाहा अर्थनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासेना देव्या शिरश्चित्वा निपातितः स्वाहा ततो काकाकृतं सर्वं दैत्यसैन्यं न नाशतत् प्रहर्षं च परं चक्मुः सकला देवतागणाः स्वाहा दुष्टपुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो ननर्दिक्षाप्सरोगणाः स्वाहा ओम नमः चंडिकाय ओम श्री चंडिकाय दुर्गाय नमः ओम श्री जगदम्बार्पणमस्तु श्री मार्कण्डे पुराणे सवर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरवधो नाम तृतीयोऽध्यायः समः पर्षते दुर्गाणि विश्वानामेव सिन्धुं दुर्गापत्निः कामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुधरसि धरसे नमः अग्ने त्वं भार्यानव्यस्मान् सुस्त्यविदित दुर्गाणि विश्वा ओश्चप्रत्येतभिरान उर्वी हवातोकाय तनयाय संयोः विश्वानिनो दुर्गः जातवेद सिन्धुन्ननावा दुर्गातिवर्षि अग्ने अत्रिवन्मनसा कृणानो अस्माकं मोदिविदातनो नाम प्रथनाचितसहमानमग्निमस्मि कुवेम परमास्ततस्तात् समपर्षदित दुर्गाणि विश्वा क्षामदेवो अधिदुर्गात्पत्तिः स्वाहा ब्रह्माविष्णुरुद्रारुषेः गायत्रीष्णुरष्टछन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवताः ओम ऐं क्लीं क्लीं चामुण्डाय विच्चे स्वाहा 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 ओम अस्य श्रीनवाक्षरी महामन्त्रस्य ब्रह्मा विष्णुरुद्रारुषयः ओम गायत्रीष्णिकनिष्ठुप्छन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवताः ओम ऋषिर्वाच स्वाहा ओम शक्रादिः सुरगणानिगतिअतिवीर्ये तस्मिन् दुरात्मनिसुरारिबिले च देव्या तां दृष्ट्वा प्रणितनं ऋषिरोधरां सा वाक्भिः प्रकर्षपुलपात्मचारुदेहाः स्वाहा देव्या या तदमिदं च कदात्मशक्त्या निशेषदेवगुणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नतास्म विदधातु शुभानि सा नः स्वाहा यस्याः प्रभावमधुरं भगवानन्दो ब्रह्माहरश्च महि वक्तुमलम्बनं च सा चण्डिका अखिलजगत्परिपालनाय नाशाय च अशुभमयस्य मतिं करोतु स्वाहा या श्रीः स्वयं सुकृतिनां भवनेषु लक्ष्मीः पापात्मनां कृतियां हृदेषु बुद्धिः श्रद्धा सदां कुलजनप्रभवस्य लज्जां तां त्वां नदास्म परिपाल्य देवि विश्वं स्वाहा किं वर्णयाम त्वरूपमचिन्तमेतत् किं चादिवीर्यमसुरक्षेवारि भूरि किं चाकवेषु चरितानि तवाधियानि सर्वेषु देवसुरदेवगणादिकेषु स्वाहा हेतुः समस्तजगदां त्रिगुणाभिदोषैः न्यायसे हरिहरादिभिरप्यवारा सर्वाश्रया अखिलमिदं जगदं शभूतम् अव्याकृता हि परमा प्रगतिस्तमादि स्वाहा तृप्तिं म्रियादि सकलेषु महेषु देवी स्वाहा शिवै सकगुणस्य च तृप्तिहेतुः उच्चारिसे त्वमतएव जनैः स्वधा च स्वाहा या मुक्तिहेतुरविचिन्त्य महावृतात्वम् अभ्यस्यसे सुनिधेन्द्रियतत्त्वसारीः मोक्षार्थिभिर्मुनिभिरस्य समस्तदोषैः विद्यासि सा भगवती परमाहि देवी स्वाहा शब्दात्मिका सुविमलर्गजशां निधानम् उद्गीतरम्यपदपाठपदां च साम्नां देवी त्री भगवती भवभावनाय वार्ता च सर्वजगतां परमार्थिगन्धि स्वाहा मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनवरसङ्घ श्रीः कैडभारिकृतैककृतातिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा स्वाहा एषः सममलं परिपूर्णचन्द्र बिम्बानुगारिकनवोत्तमकान्तिकान्तम् अत्यद्भुतं प्रगतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण स्वाहा दृष्ट्वा तु देवी
कुपितं भुकुडीकराळं उद्यश्य शशाङ्कसदृशश्च वियन्न सद्यः प्राणान्ममोच महिषस्तततीव चित्रं कैर्जीविते हुकुपितान्तकदर्शनेन स्वाहा देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि को भवती कुलानि विज्ञातमेततु नैव यदस्तमेतं नीतं बलं सुविपुलं महिषासुरस्य स्वाहा ते सम्मता जनपदेषु धनानि तेषां यशां सिनजसि तति धर्मवर्गः तन्यास्त एव निवृता न च वृद्ध्यतारा येषां सदा अभ्युदयता भवती प्रसन्ना स्वाहा धर्म्याणि देवि सकलानि सदैव कर्माणि ध्यातृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रियाति च ततो भवति प्रसादात् लोकत्रये अपि फलदा ननु देविधेन स्वाहा दुर्गे स्मृता हरसि वीतिमशेषजन्तोः स्वस्तेक स्मृता मतिमतीव शुभां ददासि दारिद्र्यदुःखभयकारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्त स्वाहा येऽपि हृदयर्चकतुपैति सुखं तदैते कुर्वन्तु नाम नराय चिराय चापं सङ्ग्राममृत्युमतिगम्यतिगं प्रियान्धु मध्वेति नो नमहितान् विनिहंसि देवि स्वाहा दृष्टैव किं न भवति भररोधि भस्म सर्वासुरा नरिषु यत् गृह्णोषि शस्त्रं लोकान् प्रियान्तु रिपवो अपि शस्त्रभूताः इत्थं मतिर्भवति तेष्वखितेषु सात्ति स्वाहा खड्गप्रभानगरविस्फुरणैस्ततोग्रैः शूलाग्रकान्तिनिमुखेन दृश्वासुराणां यन्नागता विलियमंशमिदिन्दुखण्ड योग्याननं तव विलोकेदं तदेतत् स्वाहा दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतव चिन्तवतुल्यमन्यैः वीरं चहन्द्र कृतदेव पराक्रमाणां वैरिष्वपि प्रकृतैव तया ते त्वं स्वाहा केनोपमा भवतु तस्य पराक्रमस्य रूपं च शत्रु हैकारितिहारिपुत्र चित्ते कृपा समरनिष्ठुरदा च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि स्वाहा त्रैलोक्यमेतदखिलं विपुनाशनेन त्रातं त्वया समरमूर्तिनित्यभ्यगत्वा नेतादिवं विपुगणाभयमभ्यवास्थम् अस्माकमन्मद सुरारिभवं नमस्ते स्वाहा शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके खण्डास्वनेन नः पाहि चावज्यानि स्वनेन च स्वाहा प्राच्यां रक्ष प्रतीचां च चण्डिके रक्ष दक्षिणे ब्राह्मणेन न शूलस्य उत्तरस्यां तदेशिरि स्वाहा सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मां तदा भुवं स्वाहा खड्गशूलगदादीनि यानि चास्त्राणि ते अम्बिके करवल्लवसङ्गीनि तैरस्मारक्षतः सर्वतः स्वाहा ऋषिर्वाचकः स्वाहा एवं स्तुता सुरेर्दिव्यैः कुस्मेर्दन्तुलोद्भवैः अर्चिता च गदां धात्री तथा गन्धानुलेपनैः स्वाहा भक्त्या समस्तैस्तदशैः दिव्यधूपे सुधूपिताः रागप्रसादसुमहि समस्तान् प्रणतान् सुरान् स्वाहा देवी वाच स्वाहा प्रेदां तृतशाः सर्वे यदस्मत्तिभिवाञ्छितं स्वाहा देवावूचुः स्वाहा भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यतयं निखतः शत्रुः अस्माकं महिषासुरः स्वाहा यदि वा विपरोधेयः त्वयास्माकं महेश्वरः संस्मृता त्वं नो हिंसेता परमावतः स्वाहा यश्च मर्त्यगस्तवैरेभिः त्वां स्तोषस्त्यमलानने तस्य वित्तर्थे विभोैः धनदारादिसम्पदां स्वाहा वृद्धे अस्मत्प्रसन्ना त्वं भवेता सर्वदाम्बिके स्वाहा ऋषिवाच स्वाहा इति प्रसादिता देवीः जगदोऽर्थे तथान्मनः तथेत्युक्त्वा भगवती रघोवां रघुता नृभा स्वाहा इत्येतत्कथितं भूव सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्रेहिदेशिनि स्वाहा पुनश्च गौरी देहात् सा समुद्भूता यदा भवत् वधाय दुष्टदैध्यानां तथा शुम्भनशुम्भयोः स्वाहा श्री ॐ